श्रीम नारायण नमः। ओम श्री सीताराम चंद्राभ्याम नमः। श्रीमद् वाल्मीकि रामायण बालकांडम षष्ठीतमः सर्गः। तपोबलदान ग्रात्वा विवाशिष्ठान् समहोदयान् ऋषिमध्ये महातेजा विश्वामित्रो विवासते अयम विश्वाकूदायादिसंकुरिति विश्रुतः धर्मिष्ठस्य वदानिसे मां च श्रवणं गतः। स्वेनानेन शरीरेण देवलोक जिगीषया यथायं सो शरीरेण देवलोकं गमिष्यति तदा प्रवर्तेतां यज्ञो भवद्भिः मया सह। विश्वामित्र वचा श्रुत्वा सर्वयो महर्षया ऊचौ समेता सहसा धर्मज्ञा धर्मसहितम् अयं कुशकदायदो मुनिः परं कोपिनः यदाय वचनं सम्यगे तत् कार्यं न संशयः। अग्निकल्पो हि भगवान् शापं दास्यति रोषतः तस्मात् प्रवर्तेतां यज्ञः सशरीरो यथा दिवि गच्छेद् स्वाकूदायदो विश्वामित्रस्य तेजसा। अग्निकल्पो हि भगवान् शापं दास्यति रोषतः तस्मात् प्रवर्तेतां यज्ञः सशरीरो यथा दिवि गच्छेद् स्वाकूदायदो विश्वामित्रस्य तेजसा। तथा प्रवर्तेतां यज्ञः सर्वे समधितिष्ठते एवमुक्त्वा महर्षया संजौरुस्ता कृतास्तदा प्रवर्तेतां यज्ञः सर्वे समधितिष्ठते एवमुक्त्वा महर्षया संजौरुस्ता क्रियास्तदा। याजकस्य महातेजा विश्वामित्रो अभवत्कृतो ऋत्वश्चानुपूर्वेण मन्त्रवन् मन्त्रकोविदा चक्रु सर्वाणि कर्माणि यथा कल्पं यथा विधि। तदा कालेन महता विश्वामित्रो महातपा चकारावायनं तत्र भागार्थं सर्वदेवताः नाभ्यागमस्तदा तत्र भागार्थं सर्वदेवताः। तथा कूप समाविष्टो विश्वामित्रो महामुनि स्वं बुद्धिं सक्रोधं त्रिशङ्कुम् इदम् अब्रवीत। पश्चिमे तपसो वीर्यं स्वार्जितस्य नरेश्वर ये स्वां स्वशरीरं नयाम स्वर्गमोजसा। पश्चिमे तपसो वीर्यं स्वार्जितस्य नरेश्वर ये स्वां स्वशरीरं नयाम स्वर्गमोजसा। दुष्प्रापं स्वशरीरं स्वर्गं गच्छे नरेश्वर स्वार्जितं किञ्चिदप्यस्ति मया हि तपसा फलम् राजस्त्वं तेजसा तस्य सशरीरो दिवं व्रजे। उक्तवाक्ये मनो तस्मिन् सशरीरो नरेश्वरादिवं जगाम काकुत्स्थे मुनीनां पश्यतां तदा। स्वर्गलोकं गतं दृष्ट्वा त्रिशङ्कुं पाकशासना स सर्वे सुरगणैरिदं वचनम् अब्रवीत्। त्रिशङ्को गच्छे भूयस्तुं नासि स्वर्गकृतालयः गुरुशापदो मूढपते भूं वाक्शिराः। ये मुक्तो महेन्द्रेण त्रिशङ्कुर अपतत् पुनः विक्रोशमान् शास्त्रायीत विश्वामित्रं तपोधनम्। ये मुक्तो महेन्द्रेण त्रिशङ्कुरे अपतते पुनः वृकोशमानस्त्राहि देवि स्वामित्रं तपोधनम्। तच्छ्रुत्वा वचनं तस्य कोशमानस्य कौशिका रोषमाहारयत् तीव्रं तृष्टितिष्ठित चाब्रवीत्। ऋषिमध्ये सा तेजस्वी प्रजापतिरेवाप्रहारसिन्ध षण्मार्गस्थान् सप्तर्षीन् अपरान् पुनः नक्षत्रवंशम् अपरं सजते क्रोधिमूर्छिता। दक्षिणां दिशम् आस्ताय ऋषिमध्ये महातपः सृष्ट्वा नक्षत्रवंशं च क्रोधेन खलु स्वीकृता। अन्यमिन्द्रं करिष्यामि लोको वा स्यादिनिन्द्रकः अन्यमिन्द्रं करिष्यामि लोको वा स्यादनिन्द्रकः। देवतान्यपि साक्रोधा दृष्टं समुपचक्रमे। तथा परं सम्भ्रान्ता सरिसङ्गा सुरासुरा विश्वामित्रम् आत्ममानम् ऊचूसानुनयं वचः। अयं राजा महाभाग गुरुसाप परीक्षितः सशरीरुदं यातुं नाहरयत्यो तपोधन। तेषां तद्वचनं श्रुत्वा देवानां मुनिपुङ्गवा आब्रवीदसो महद्भागं कौशिकाः सर्वदेवताः। सा शरीरसभद्रं वस्त्रिशङ्कुरस्य भूपते आरोहणं प्रति ज्ञातुं नानृतं कर्तुमुत्से। स्वर्गो वस्तु सा शरीरस्य शङ्कुरस्य शाश्वता नक्षत्राणि च सर्वाणि मामिकानि ध्रुवाण्यथ। यावल्लोका दृश्यन्ते तिष्ठन्ते तान् सर्वसा यत् कृतान् सुराः सर्वे तदनु ज्ञातुम् अर्हत्।
एव मुक्ता सुरा सर्वे प्रत्युचूर्मुनिपुङ्गुम् एवं भवतु विभद्रं ते तिष्ठन्तु वेदान् सर्वशः गग्नेतान्यनेकान् वैश्वानरपथान् वै नक्षत्राणि पुनिश्रेष्ठेस्ते सुज्योतिषुजाज्वलन् आवाक्स्रांस्त्रिसङ्कुशतुमवरसन्निभा नक्षत्राणि मुनिश्रेष्ठे तेषु ज्योतिषु जाज्वलन् आवाङ्गस्रांस्त्रिसङ्कुशे तिष्ठत्वमवरसन्निभा अनुयास्यन्ति चेतान् ज्योतिषींसि नृपसत्त्वं कृतार्थं कृतिमन्तं च स्वर्गलोकतं यदा विश्वामित्रोस्तु धर्मात्मा सर्वदेवैरभिष्टुतः विश्वामित्रस्तु धर्मात्मा सर्वदेवैरभिष्टुतः ऋषिमध्ये महातेजा वाढमित्येव देवताः ततो देवा महात्मनो ऋषस्य तपोधना जगमुरिथागतं सर्वे यज्ञस्यान्ते नवोत्वम् इत्यार्षे श्रीमन्तरामायणे वाल्मीकि आदिकाव्ये बालखण्डे षष्टितमः सर्गः ॐ नमो नारायण श्रीमन्नारायणाय नमः नमो नारायण श्रीमन्नारायणाय नमः नमो नारायण श्रीमन्नारायणाय नमः नमो नारायण श्रीमन्नारायणाय नमः नमो नारायण श्रीमन्नारायणाय नमः।